आयुजेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवेनं देवताभिरुद्धरति यावतीर्वै देवतास्ता सर्वा वेदविदि ब्राह्मणेव सन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्याम्नाः श्रीलङ्के कीर्तये एता देव देवताः प्रीणाति पर्याप्त्यापन्दराय सर्वस्तोमोतिराप्तौतमहर्भवति सर्वस्याप्त्यै सर्वस्य सिद्ध्यै सर्वमेव तेनाप्नोति सर्वं जयति शतं जीव शरदो वर्धमानश्च निगमो भवति शतमिति शतं दीर्घमायुर्मर्दयेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्था अग्ने हविषो दुषाणो धृतप्रतीको धृतयो निरेति धृतं दीर्घामचारगव्यं तदेव क्षोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्